सायंकालस्य 7:30 जातम्। अहं कार्यालयतः विलम्बेन आगतोऽस्मि। बुभुक्षा अपि अस्ति। किम् अद्य अहं व्लाग् इत्यस्य निर्माणं कर्तुं शक्ष्यामि न वा इति प्रश्नं जातम्। परन्तु केवलं 5 वाक्यानि वक्तव्यानि। मिनिमम् 5 वाक्यानि। मिनिमम् इत्यस्य संस्कृतभाषायां किं जानन्ति वा? न जानाति। ओ भैया, मुझे एक टिश्यू पेपर देना। मेरे लिए एक शैम्पू ऑर्डर करना। टिश्यू पेपर शैम्पू इत्यस्य हिंदी भाषायां किं जानन्ति वा? न जानन्ति। परन्तु it does not stop you from speaking Hindi. Don't let that single word stop you from speaking Sanskrit to the extent you know. अहं संस्कृतं वदामि, भवान् अपि वदतु 5 वाक्यानि।